संभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो अधिपतिर्ब्रह्मा शिवमेस्तु सदा शिवम् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अघोरेभ्यो अथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेस्तु रुद्ररूपेभ्यः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकारणाय नमो बलविकारणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः सधोजातं प्रपद्यामि सधोजाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद भवाय नमः नमः सायं नमः प्रातः नमो रात्र नमो दिवा भवाय च सर्वाय चोभाभ्यां करं नमः यस्य निःश्वसितं वेद यो वेदभ्यो अखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थं महेश्वरं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिं वर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षी